अथ सप्तविंशः सर्गः। अभिषिक्ते तु सुग्रीवे प्रविष्टे वानरे गुहाम् आजगाम सह भ्रात्रा रामः प्रस्रवणम् गिरिम्। शार्दूलमृगसङ्घुष्टम् सिंहैर्भीमरवैर्वृतम् नानागुल्मलतागूढम् बहुपादपसङ्कुलम् वृक्षवानरगोपुच्छैर्मार्जारैश्च निषेवितम् मेघराशिनिभम् शैलम् नित्यम् शुचिकरम् शिवम्। तस्य शैलस्य शिखरे महतीमायताम् गुहा प्रत्यगृह्णीतवासार्थम् रामः सौमित्रिणा सह कृत्वा च समयम् रामः सुग्रीवेण सहानघः। कालयुक्तम् महद्वाक्यमुवाच रघुनन्दनः। विनीतम् भ्रातरम् भ्राता लक्ष्मणम् लक्ष्मिवर्धनम्। इयम् गिरिगुहा रम्या विशाला युक्तमारुता। अस्याम् मत्स्याम सौमित्रे वर्षरात्रमरिन्दमा। गिरिशृङ्गमिदम् रम्यमुत्तमम् पार्थिवात्मजा। श्वेताभिः कृष्णताम्राभिः शिलाभिरुपशोभितम् नानाधातु समाकीर्णम् नदीदर्दुरसंयुतम् विविधैर्वृक्षषण्डैश्च चारुचित्रलतायुतम् नानाविहगसङ्घुष्टम् मयूरवरणादितम् मालतीकुन्दगुल्मैश्च सिन्धुवारैः शिरीषकैः कदम्बार्जुनसर्जैश्च पुष्पितैरुपशोभितम्। इयम् च नलिनी रम्या फुल्लपङ्कजमण्डिता। नातिदूरे गुहायानौ भविष्यति नृपात्मजा। प्रागुदक्प्रवणे देशे गुहा साधु भविष्यति। पश्चाच्चैवोन्नता सौम्य निवातेयम् भविष्यति। गुहाद्वारे च सौमित्रे शिला समतला शिवा। कृष्णा चैवायता चैव भिन्नाञ्जनचयोपमा। गिरिशृङ्गमिदम् तात पश्य चोत्तरतः शुभम्। भिन्नाञ्जनचयाकारमम्भोधरमिवोदितम् दक्षिणस्यामपि दिशि स्थितम् श्वेतमिवाम्बरम् कैलासशिखरप्रख्यम् नानाधातुविराजितम् प्राचीनवाहिनीम् चैव नदीम् भृशमकर्दमाम्। गुहायाः परतः पश्य त्रिकूटे जाह्नवीमिव। चन्दनैस्तिलकैः सालैस्तमालैरतिमुक्तकैः पद्मकैः सरलैश्चैव अशोकैश्चैव शोभिताम् वानीरैस्तिमिदैश्चैव बकुलैः केतकैरपि हिन्तालैस्तिनिशैर्नैपैर्वेतसैः कृतमालकैः तीरजैः शोभिता भाति नानारूपैस्ततस्ततः वसनाभरणोपेता प्रमदेवाभ्यलङ्कृता शतशः पक्षिसङ्घैश्च नानानादविनादिता एकैकमनुरक्तैश्च चक्रवाकैरलङ्कृता पुलिनैरतिरम्यैश्च हंससारससेविता प्रहसन्त्येव भात्येषा नानारत्नसमन्विता क्वचिन्नीलोत्पलैश्छन्ना भाति रक्तोत्पलैः क्वचित् क्वचिदाभाति शुक्लैश्च दिव्यैः कुमुदकुड्मलैः पारिप्लवशतैर्जुष्टा बर्हिः क्रौञ्च विनादिता रमणीया नदी सौम्यमुनिसङ्घनिषेविता। पश्य चन्दनवृक्षाणाम् पङ्क्तीः सुरुचिरा इव ककुभानाम् च दृश्यन्ते मनसैवोदिताः समम्। अहो सुरमणीयोऽयम् देशः शत्रुनिषूदना। दृढम् रंस्याव सौमित्रे साध्वत्र निवसावहे। इतश्च नातिदूरे सा किष्किन्धा चित्रकानना। सुग्रीवस्य पुरी रम्या भविष्यति नृपात्मजा। गीतवादित्र निर्घोषः श्रूयते जयताम् वरा। नदताम् वानराणाम् च मृदङ्गाडम्बरैः सह लब्ध्वा भार्याम् कपिवरः प्राप्य राज्यम् सुहृद्वृतः। ध्रुवम् नन्दति सुग्रीवः सम्प्राप्य महतीम् श्रियम्। इत्युक्त्वान्यवसत्तत्र राघवः सह लक्ष्मणः। बहुदृश्यदरीकुञ्जे तस्मिन् प्रस्रवणे गिरौ सुसुखे हि बहुद्रव्ये तस्मिन् हि धरणीधरे वसतस्तस्य रामस्य रतिरल्पापि नाभवत्। हृताम् हि भार्याम् स्मरतः प्राणेभ्योऽपि गरीयसी। उदयाभ्युदितम् दृष्ट्वा शशाङ्कम् च विशेषतः आविवेशनतम् निद्रा निशासु शयनम् गतम्। तत्समुत्थेन शोकेन बाष्पोपहत चेतनम्। तम् शोचमानम् काकुत्स्थम् नित्यम् शोकपरायणम्। तुल्यदुःखोऽब्रवीद्भ्राता लक्ष्मणोऽनुनयम् वचः। अलम् वीरव्यथाम् गत्वा न त्वम् शोचितुमर्हसि। शोचतो ह्यवसीदन्ति सर्वार्था विदितम् हि ते। भवान् क्रियापरो लोके भवान् देवपरायणः। आस्तिको धर्मशीलश्च व्यवसायी च राघव। न ह्यव्यवसितः शत्रुम् राक्षसम् तम् विशेषतः। समर्थस्त्वम् रणे हन्तुम् विक्रमे जिह्मकारिणम्। समुन्मूलय शोकम् त्वम् व्यवसायम् स्थिरीकुरु। ततः सपरिवारम् तम् राक्षसम् हन्तुमर्हसि। पृथिवीमपि काकुत्स्थससागरवनाचला। परिवर्तयितुम् शक्तः किम् पुनस्तम् हि रावणम्। शरत्कालम् प्रतीक्षस्व प्रावृट्कालोऽयमागतः। ततः स राष्ट्रम् सगणम् रावणम् तम् वधिष्यसि। अहम् तु खलु ते वीर्यम् प्रसुप्तम् प्रतिबोधये। दीप्तैराहुतिभिः काले भस्मच्छन्नमिवानलम्। लक्ष्मणस्य हि तद्वाक्यम् प्रतिपूज्य हितम् शुभम्। राघवः सुहृदम् स्निग्धमिदम् वचनमब्रवीत्। वाच्यम् यदनुरक्तेन स्निग्धेन च हितेन च। सत्यविक्रमयुक्तेन तदुक्तम् लक्ष्मणत्वया। एष शोकः परित्यक्तः सर्वकार्यावसादकः। विक्रमेष्वप्रतिहतम् तेजः प्रोत्साहयाम्यहम्। शरत्कालम् प्रतीक्षिष्ये स्थितोऽस्मि वचने तव। सुग्रीवस्य नदीनाम् च प्रसादमनुपालयन्। उपकारेण वीरस्तु प्रतिकारेण युज्यते। अकृतज्ञो प्रतिकृतो हन्ति सत्त्ववताम् मनः। तदेव युक्तम् प्रणिधाय लक्ष्मणः कृताञ्जलिस्तत्प्रतिपूज्य भाषितम्। उवाच रामम् स्वभिरामदर्शनम् प्रदर्शयन् दर्शनमात्मनः शुभम्। यथोक्तमेतत्तव सर्वमीप्सितम् नरेन्द्रकर्ता न चिरात्तु वानरः। शरत्प्रतीक्षः क्षमतामिमम् भवान् जलप्रपातम् रिपुनिग्रहे धृतः। नियम्य कोपम् परिपाल्यताम् शरत्क्षमस्व मासाम् चतुरो मया सह। वसाचलेऽस्मिन् मृगराजसेविते संवर्तयन् शत्रुवधे समर्थः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 27 सर्गः।